दशकम् 18 पृथुचक्रवर्ती चरितम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यतितमतिः राजवर्यः त्वत्पादे निहितमनावनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराध्यै उपनिहितकठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्राचिरपरिरक्षिते तदङ्गे त्यक्तागे परिमथितादतोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातपृथुरिति तापसोपदिष्टैः सूताद्यै परिणुतभाविभूरिवीर्यः वेनात्याकबलितसम्पदं दरिद्रीम् आक्रान्तां निजधनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानं यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमक एत्य नीचवेषः हृत्वास्तं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वं तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।